सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। प्रवचने शक्तिः। काशीनगरे कश्चन सन्न्यासी आसीत्। सः प्रतिदिनं सायं प्रातः च प्रवचनं करोति स्म। तत् श्रोतुं सहस्राधिकाः जनाः सम्मिलन्ति स्म। तदीयं प्रवचनं जनान् मन्त्रमुग्धान् करोति स्म। नगरस्य केचन पण्डिताः कदाचित् तस्य प्रवचनं श्रोतुं गतवन्तः। प्रवचनस्य समाप्तेः अनन्तरं ते परस्परम् अवदन्, एतस्य प्रवचने असाधुशब्दाः एव बहवः। ग्राम्यशब्दानां प्रयोगः अधिक्येन। पण्डितैः श्रोतुं योग्यं प्रवचनं न एतत् इति। तदा कश्चन विद्वान् अवदत्, एतस्य प्रवचनकारस्य भाषा उत्कृष्टा नास्ति इति तु सत्यं। तथापि तस्य प्रवचनं श्रोतुं तावन्तः जनाः किमर्थम् आगच्छन्ति? किमर्थं ते तस्य प्रवचनं श्रद्धया शृण्वन्ति? तस्य वचने तादृशी विशिष्टा शक्तिः का स्यात् इति। प्रवचनकारस्य वचनस्य शक्तेः मूलम् अजानन्तः ते पण्डिताः। कदाचित् तस्य गृहं गत्वा स्वस्य जिज्ञासां श्रावितवन्तः। तदा सः सन्न्यासी अवदत्, मम प्रवचनस्य भाषा उत्कृष्टा नास्ति इति भवन्तः यत् वदन्ति तत् सत्यमेव। यतः अहं न विद्वान्, अहम् अस्मि पामरः कश्चन। अतः मम प्रवचने शास्त्रप्रतिपादनं न दृश्यते। तथापि मम प्रवचनं जनान् मन्त्रमुग्धान् करोति। यत् तस्य कारणम् अनुभवः। अनुभवजन्या शक्तिः भवति मम प्रवचने। जगति यद्यत् प्रचलति तत् सूक्ष्मेक्षिकया दृष्ट्वा तानि एव अहम् उदाहरामि। सरलानि तत्त्वानि एव अहं निरूपयामि। जनैः तदेव अवगम्यते इति। तस्य वचनं श्रुत्वा पण्डिताः समाहिताः जाताः। सः एव महात्मा अग्रे कबीरः इति विख्यातः जातः।